நமஸ்காரம். ஹரி ஓம். நமஸ்காரம் எல்லாருக்கும். நம்ம அந்த சூரிய சதகம் பார்த்துக்கிட்டு இருக்கோம். ஸ்லோக நம்பர் 10 வரைக்கும் பார்த்தாச்சு. இன்றைக்கி ஸ்லோக நம்பர் 11லேருந்து பார்க்கலாம். ஸ்ப்ளிட்டுக்கு போகலாம். தாரா ராயோ தனாயா காமா பதி சபதி கரா காமா லம்ப பூதாஃப் பிரபாத்தே தத்வா லோகைக தீபாஸ் த்ரிதஷ பதி புர பிரஸ்திதௌ வீத்ய ஏவ நிர்வாணோத் யோகி யோகி பிரக மனிஜ தனு துவாரி வேத்ராய மாணாக. விசர்க போட்டு முடிச்சுக்கோங்க. ஃபோர்த் லைன் த்ராலேருந்து ஆரம்பிக்கணும். த்ராயந்தாம் தீவிர பானுர் திவச முக சுகா ரஷ்மயः விசர்க ஹெச்சு கல்மஷாத்வஹ धारारायो धनाया पदि सपदि करालम्बभूताः प्रपाते तत्त्वा लोकैकदीपास्त्रिदशपतिपुरप्रस्थितौ वीत्य एव निर्वाणोद्योगी योगी प्रगमनिजतनुद्वारि वेत्रायमाणाः त्रायन्तां तीव्रभानोर्दिवसमुखसुखा रश्मयः कल्मषाद्वः. அடுத்து ஸ்லோகம் நம்பர் 12. பிராச்சி பிராகா சரந்தியோ நதி சிர மச்சலே சாரு சூடா மணித்வம் முஞ்சந்த் யோ ரோச்ச நாபஃப் விசர்க எஃப் பிரச்சுர மிவ திஷா முச்ச கைஷ் சர்ச்ச நாய. தேர்ட் லைன் சாட்டூத் கைஷ் சக்கர நாம்னாம் சது சதுர மவி சலைர் லோச்சனை ரர்ச்சிய மானா மானாக விசர்க போட்டு முடிச்சுக்கங்க. சேஷ்டந்தாம் சிந்திதா நாம் உச்சித மச்சர மாஷ் செண்டரோ சீரு சோ வஹ. प्राची प्रागाचरन्त्यो नतिचिरमचले चारुचूडामणित्वं मुञ्चन्त्यो रोचनाभः प्रचुरमिव दिशा मुच्चकैश्चर्चनाय चाटुत्कैश्चक्रनाम्नां चतुरमविचलैर्लोचनैर्रक्ष्यमाणाः चेष्टन्तां चिन्तितानामुचितमचरमांश्चण्डरो चीरुचोवः. அடுத்து ஸ்லோக நம்பர் 13. ஏக்கம் ஜோதிர் திருஷௌ த்வே காமா த்ரிஜகதி கதிதான் காமா யப்ஜாஸ் யைஷ் சத்துர்பிஹி. செகண்ட் லைன் பூதானாம் பஞ்சமம் யான் யல மிருதுஷு ததா ஷட் சு நானா விதானி. தேர்ட் லைன் யுஷ்மாக்கம் தானி சப்த த்ரிதஷ முனி நுதான் யஷ்ட திக் பாஞ்சி பானோஹோ விசர்க போட்டு முடிச்சுக்கோங்க. ஃபோர்த் லைன் யாந்தி பிராண் ஹே இன்னும் ஃபஸ்ட்டு ஹே செகண்ட் பிராண் ஹே நவத்வம் தஷ ததத்து சிவம் தி திதீ நாம் சதானி. एकं ज्योतिर्दृशौ द्वे त्रिजगति गतितान् यब्जजास्यैश्चतुर्भिः भूतानां पञ्चमं यान् यलमृतुषु तथा षट्सु नानाविधानि युष्माकं तानि सप्तत्रिदशमुनिनुतान् यष्टदिग्भाञ्जिभानोः यान्ति प्राणे नवत्वं दश दधतु शिवं दीधितीनां शतानि. அடுத்து ஸ்லோக நம்பர் 14. ஆவృత్తి பிராந்த விஸ்வாஷ் அந்த விசர்கம் வந்து இஷ் ஸ்ரம மேவ தத தஷ் விசர்கம் வந்து இஷ் ஷோஷி நஸ் அந்த விசர்கம் வந்து is ஸ்வோஷ் மணி வ. செகண்ட் லைன் கிரீஷ்மே. दावाग्नि तप्ता इव रसमसकृद्। ये धरित्र्या धयन्ति। Third line, ते प्रावृष्यात् तपाना तिशय रुज इवो ध्वान्त तोया हिमर्तौ। मार्तण्डस्या प्रचण्डाश्चिरमशुभभिदे भीषवो वो भवन्तु। आवृत्तिभ्रान्तविश्वाश्रममिव ददतः शोषिणस्वोष्मणेव ग्रीष्मे दावाग्नितप्ता इव रसमसकृद् ये धरित्र्या धयन्ति। ते प्रावृष्या तपानातिशयरुज इवो ध्वान्ततो याहिमर्तौ। मार्तण्डस्या प्रचण्डाश्चिरमशुभभिधे भीषवो वो भवन्तु. அடுத்து ஸ்லோக நம்பர் 15. தன்வானா திக்வதூநாம் சமதிக மதுரா லோக ரம்யா ம வஸ்தாம். அந்த இம் போட்டு முடிச்சுக்கங்க. செகண்ட் லைன் ஆலேருந்து ஆரம்பிக்கும். ஆரூட பிரௌಢி லேஷோத் கலித கபிலி மாலங்கிருத்திஹ் விசர்க ஹெச் கேவலைவ. தேர்ட் லைன் உஜ்ரும்பாம் போஜ நேத்ர द्युतिनि தினமுகே கிஞ்சித் உத்பித்ய மானா. ஷ்மஷ் ஃபோர்த் லைன் ஷ்மஷ்ரு ஸ்ரேணீவ பாசாம் திஷது தசசதி ஷர்ம கர்மத் விஷோவஹ. तन्वाना दिग्वधूनां समधिकमधुरा लोकरम्यामवस्थाम् आरूढप्रौढिलेशोत्कलितकपिलिमालङ्कृतिः केवलैव। उज्जृम्भां भोजनेत्रद्युतिनिदिनमुखे किञ्चिदुद्भिद्यमाना श्मश्रुश्रेणीव भासां दिशतु दशशति शर्म घर्मत्विषोवः. அடுத்து ஸ்லோக நம்பர் 16. மௌலீன் தோர் மௌஷ மோஷீத் द्युति மிதி விருஷ பாங் கேன யஷ் விசர்க யஷ் சங்கி நேவ பிரத்ய குரோத் தாட்டி தாம் भोरुह कुहर गुहा सुस्थि तेनेव धात्रा कृष्णेन ध्वान्त कृष्णस्वतनु परिभव त्रस्नु ने वस्तु तोलम्. फोर्थ लाइन त्राणायस् तात नीया नपि तिमिर रिपोस् विसर्ग is सत्विषाम् उद्गमो वह. मौलीन्दोर्मौषमोषि द्युतिमिति वृषभाङ्केन यः शङ्किणेव प्रत्यग्रोधाटिताम्भोरुहकुहरगुहा सुस्थितेनेव धात्रा कृष्णेन ध्वान्तकृष्णस्वतनुपरिभवत्रस्नुने वस्तुतोलम् त्राणायस्तातनीयानपि तिमिररिपोः सत्विषामुद्गमो वः. அடுத்து ஸ்லோக நம்பர் 17. விஸ்தீர்ணம் व्योम दीर्घास् विसर्ग is सपदि दश दिशो व्यस्त वेलां भसोब्धीन्. सेकंड लाइन कुर्वद्भिर्दृश्य नाना नग नगर नगा भोग पृथ्वीं च पृथ्वीम्. थर्ड लाइन पद्मिन् युच्छ वास्यतेयै रुषसि जगदपि ध्वंस இத் வாத்த மிஸ்ராம். அந்த இம் போட்டு முடிச்சுக்கோங்க. ஃபோர்த் லைன் ஊலேருந்து ஆரம்பிக்கும். உஸ்ரா விஸ்ரம் ச யந்தோ துருத மனபி மத்தம் தே சஹஸ்ர த்விஷோ வஹ. विस्तीर्णं व्योम दीर्घा सपदि दश दिशो व्यस्तवेलाम्भसोऽब्धीन् कुर्वद्भिर्दृश्य नाना नग नगर नगा भोगपृथ्वीं च पृथ्वीं पद्मिन्युच्छ्वास्यतेयैरुषसि जगदपि ध्वंसयित्वातमिस्राम् उस्राविस्रंसयन्तु द्रुतमनभिमतं ते सहस्रत्विषो वः. அடுத்து ஸ்லோக நம்பர் 18. அஸ்த व्यस्त त्व शून्यो निज रुचिर निशा नश् வரஹ் விசர்க ஹெச் கர்த்து மீஷஹ ஓ வந்து அடிச்சுட்டு விசர்கா போட்டு முடிச்சுக்கோங்க. செகண்ட் லைன் விஸ்வம் வேஷ் மேவ தீபஃப் விசர்க எஃப் பிரதி ஹத திமிரம் எஃப் விசர்க எஃப் பிரதேஷ ஸ்திதோபி. தேர்ட் லைன் திக்காலா பேக்ஷ யாசௌ திரிபுவன மட்ட தஸ் திக் திக்ம भानोर् नवाख्यां. फोर्थ लाइन यातश् विसर्ग इश् शात क्रतव्यां दिशि दिशतु शिवं सोर्चि षा मुद्गमो वः. अस्तव्यस्तत्वशून्यो निजरुचिरनिशान्नश्वरः कर्तुमीशः विश्वं वेश्मीव दीपः प्रतिहततिमिरं यः प्रदेशस्थितोऽपि दिक्कालापेक्षयासौ त्रिभुवनमटतस्तिग्मभानो नवाख्यां यातशातक्रतव्यां दिशि दिशतु शिवं सोर्चिषाद्मुद्गमो वः. அடுத்து ஸ்லோக நம்பர் 19. மாகான் ம்லானிம் மிருணாலி மிருது ரிதி தயையே வாப்ர விஷ்டோ he லோகம். செகண்ட் லைன் லோகா லோகஸ்ய பார்ஷ்வம் பிரதபதி ந பரம் எஸ் ததாख्यार्थमेव. தேர்ட் லைன் ஊர்த்வம் பிரம்மாண்ட கண்ட ஸ்புடன பய பரித் யக்த தைர்யோ द्युसीम्नि. फोर्थ लाइन स्वेच्छा वश्याव काशा वधिरवतु सवस्तापनो रोचि रोगः. मागान्म्लानीं मृणाली मृदुरिति दयये वा प्रविष्टो हि लोकं लोकालोकस्य पार्श्वं प्रतपति न परं यस्तदाख्यार्थमेव ऊर्ध्वं ब्रह्माण्डखण्डस्फुटनभयपरित्यक्तधैर्योद्युसीम्नि स्वेच्छावश्यावकाशावधिरवतु सवस्तापनो रोचिरोगः. அடுத்து ஸ்லோக நம்பர் 20. அஷ்யாமஹ் விசர்க ஹெச் கால ஏகோ ந பவதி புவனான் தோப்பி வீத்தேந்தகாரே. செகண்ட் லைன் சத்யஃப் விசர்க எஃப் பிராலேய பாதோ ந விலய மச்சலஷ் சந்திரமா அப்யுபைதி. தேர்ட் லைன் பந்தஸ் விசர்க is சித்தாஞ்சலி நாம் நஹி குமுத வனஸ்யாபி யத்ரோ ஜிஹானே யத்ரோஜ் ஜிஹானே. ஃபோர்த் லைன் தத் பிராத்தஃப் பிரேக்ஷணீயம் திஷது தினபதேர் தாம காமாதிகம் வஹ. अश्यामः काल एको न भवति भुवनान्तोऽपि वीतेन्धकारे सद्यः प्रालेयपादो न विलयमचलश्चन्द्रमा अप्युपैति बन्धः सिद्धाञ्जलीनां न हि कुमुदवनस्यापि यत्रोज्जिहाने तत्प्रातः प्रेक्षणीयं दिशतु दिनपतेर्धाम कामाधिकं वः. ஸ்லோக நம்பர் 20 வரைக்கும் பார்த்தாச்சு. நான் இப்போ 11லேருந்து நான் ஸ்லோவாக படிக்கிறேன், நீங்களும் என்னோட சேர்ந்து படிங்க. धारारायोधनायापदि सपदि करा लम्भभूताः प्रपाते। तत्त्वालोकैकदीपास्त्रिदशपतिपुरप्रस्थितौ वीथ्य एव। निर्वाणोद्योगी योगी प्रगमनिजतनुद्वारि वीत्रायमाणाः। त्रायन्तां तीव्रभानो दिवसमुखसुखा रश्मयः कल्मषाद्वः। प्राची प्रागाचरन्त्यो नतिचिरमचले चारुचूडामणित्वं मुञ्च्यन्त्यो रोचनाभः प्रचुरमिव दिशामुच्चकैश्चर्चनाय। चाटूत्कैश्चक्रनाम्नां चतुरमविचलैर्लोचनैरक्ष्यमाणाः। चेष्टन्तां चिन्तितानाम् उचितमचरमाश्चण्डरोचीरचोवः। एकं ज्योतिर्दृशौ द्वे त्रिजगति गदितान् यब्जजास्यैश्चतुर्भिः। भूतानां पञ्चमं यान् यलमृतुषु तथा षट्सु नानाविधानि। युष्माकं तानि सप्तत्रिदशमुनिनुतान् यष्टदिग्भाञ्जिभानोः। यान्ति प्राणे नवत्वं दश ददतु शिवं दीधितीनां शतानि। आवृत्तिभ्रान्तविश्वाश्रममिव ददतः शोषिणः स्वोष्मणेव। ग्रीष्मे दावाग्नितप्ता इव रसमसकृत् ये धरित्र्या धयन्ति। ते प्रावृष्यात्तापनातिशयरुजयिवो ध्वान्ततो याहि मर्तौ। मार्ताण्डस्या प्रचण्डाश्चिरमशुभभिदे भीषवो वो भवन्तु। तन्वाना दिग्वधूनां समधिकमधुरा लोकरम्यामवस्थाम्। आरूढप्रौढिलेशोत्कलितकपिलिमालङ्कृतिः केवलैव। उज्जृम्भां भोजनेत्रद्युतिनिदिनमुखे किञ्चिदुद्भिद्यमाना। श्मश्रुश्रेणीव भासां दिशतु दशशति शर्मघर्मात्विषोवः। मौलीन्दोर्मौषमोषि द्युतिमिति वृषभाङ्केन यः शङ्किनेव। प्रत्यग्रोद्धाटिताम्भोरुहकुहरगुहा सुस्थितेनेव धात्रा। कृष्णेन ध्वान्तकृष्णस्वतनुपरिभवत्रस्नुने वस्तुतोलं। त्राणायास्तातनीयानपि तिमिररिपोः सत्विषां मुद्गमो वः। विस्तीर्णं व्योम दीर्घा सपदि दश दिशो व्यस्तवेलाम्भसोऽब्धीन्। कुर्वद्भिर्दृश्य नानानगनगरनगा भोगपृथ्वीं च पृथ्वीं। पद्मिन्युच्छवास्यते यैरुषसि जगदपि ध्वंसयित्वातमिस्राम्। उस्राविस्रंसयन्तु धृतमनभिमतं ते सहस्रत्विषो वः। अस्तव्यस्तत्त्वशून्यो निजरुचिरनिशा नश्वरः कर्तुमीशः। विश्वं वेश्मेव दीपः प्रतिहततिमिरं यः प्रदेशस्थितोऽपि। दिक्कालापेक्षयासौ त्रिभुवनमटतस्तिग्मभानो न वाक्याम्। यातः शातक्रतव्यां दिशि दिशतु शिवं सोर्चिषामुद्गमो वः। मागान्लाणीं मृणाली मृदुरिति दयये वा प्रविष्टो हि लोकं। लोकालोकस्य पार्श्वं प्रतपति न परं यस्तदाख्यार्थमेव। ऊर्ध्वं ब्रह्माण्डखण्डस्फुटनभयपरित्यक्तधैर्योऽत्युसीम्नि। स्वेच्छावश्यावकाशावधिरवतु सवस्तापनो रोचिरोगः। अश्यामः काल एको न भवति भुवनान्तोऽपि वीतेऽन्धकारे। सद्यः प्रालेयपादो न विलयमचलश्चन्द्रमा अप्युपैति। बन्धः सिद्धाञ्जलीनां न हि कुमुदवनस्यापि यत्रो जिहाने। तत्प्रातः प्रेक्षणीयं दिशतु दिनपतिर्धाम कामाधिकं वः. இன்றைக்கி ஸ்லோக நம்பர் 20 வரைக்கும் பார்த்தாச்சு. 21லேருந்து அடுத்த கிளாஸில் பார்க்கலாம். Thank you all. நமஸ்காரம். ஹரி ஓம்.